ओम विष्णुर्विष्णुर्विष्णुः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी कुरु गुरुगत्र गंगा प्रवासे पुष्करणे एतानि पुण्यतीर्थानि पूजाय काले भवन्तु विष्णुर्विष्णुर्विष्णुः अद्य पुण्यहिनी वैशाख कृष्ण पंचम्यां पूर्वाषाढ़धनौ शुभे श्रीचन्द्रमसि तथा श्री भास्करे मे सरासिगे गोपाल सद्मनि भक्त्या श्री सप्तमुख चारिणः श्रीलक्ष्मी नृहरिभ्यः पूजयामि बुधीश्वरम् सोमवासरमाश्रित्य पराशरात्मवंशजः ऋतिकवल्लभो हर्ष दोष्यास्तु वंशरक्षणं मनसा स्मारितेनहं बुद्धेश्वराभिषेचनं कनकेश्वरकृपायै करोमि वेदवचसा श्रीकृष्णमारुतिशान मङ्किता हृदये मम हेमन्त ऋतौ हि मम श्री शोभतेन भसि यथा ॐ प्रकाशेवत ज्योति चिराय तं सुतात्मना वासुदेव विजयानन्त नारायण कृपया नारेन्द्रेण सुरेन्द्रेण रवीन्द्रेणाथवास्तु सुतः देवेन्द्रेणाशिषा काले राजेन्द्रो जनमानसे वाञ्छानिधि कृपायास्तु पङ्कजेव सुगर्भधा नर्मदा जलमाषद्य स्नात्वा पूजाभिषेचनं कृत्वा स्मरामि भूदेव देहि वरं कुलरक्षं शिरो मे सुप्रमाणेन सपथेना अहमपि च वदामि शृणु भो देव रीतिकास्तु सुजननी नो चन्मे छिन्नशिरश्च पश्यतु जननयनं भगवद्विजयस्यास्तु शिरच्छिन्नेन चापि मे शिरो मे सुप्रमाणेन सपथेनाहमपि च वदामि शृणु भो देव रीतिकास्तु सुजननी नो चेन्मे छिन्नशिरश्च पश्यतु जननयनं भगवद्विजयस्यास्तु शिरच्छिन्नेन चापि मे बुद्धेश्वर सुखेत्रस्य लक्ष्मीशस्य च सत्कृपा नर्मदा मातृवात्सल्यं राजतं च दिने दिने ॐ नमो नर्मदायुक्ता बुद्धेश्वराय मन्त्रितं दशाक्षरात्मकमन्त्रा स्तु मे सिद्धिरनेन च नमामि सोमनाथं च नमाम्यहं बुधेश्वरं नत्वाहं नर्मदेशं च नमामि कनकेश्वरं नमामि सोमनाथं च नमाम्यहं बुधेश्वरं नत्वाहं नर्मदेशं च नमामि कनकेश्वरं नमामि सोमनाथं च नमाम्यहं बुधेश्वरं नत्वाहं नर्मदेशं च नमामि कनकेश्वरं राकेशसिंहकन्यया ऋचा देव्याश्च कामना पूर्त्यस्त्वति विनम्रेण जाचेऽहं मन्दिराशया
राकेशसिंहकन्यया ऋचा देव्याश्च कामना पूर्त्यस्तुतिविनेम्रेण याचेऽहं मन्दिराशया हरि ओम्। अथ यजुर्वेद एकविंशतिऽध्यायः अथ पुरुषसूक्तम् हरि ओम्। सहस्रशीर्षः पुरुषः सहस्राख्यः सहस्रपाशः भूमिं सर्वतः स्फुरति तिष्ठतिष्ठदशङ्गुलं पुरुषा एवेदं सर्वं जलभूतं यच्च वाग्यं भूत्वामृतत्वशेषाणु जजनेनातिरोहति एतावानस्य महिमातो जायंश्च पुरुषः पादोष विश्वभूतानि त्रिपादस्यामृतं दिवि हरि ओम्। त्रिपादोऽधिपुरुषः पादोऽस्यावत् पुनः ततो विश्वं व्यक्रामः शासनासने अभिः ततो वीराण जायत वीराजो अधिपुरुषः स जातो अत्यरिचत् पश्चात् भूमिमथो पुरा तस्माज्जज्ञा सर्वभूताः संभृतं पृषदाजं पशुंस्तं चक्रे वायव्यन्नारायणग्राम्याश्च ये तस्माज्जज्ञा सर्वभूताः रुचा सामान्यजगिने छन्दांसि जगिरे तस्माज्जजुस्तस्मादजायत तस्मादस्व अजायत ये केचोभयदतः वयदतः गावोः जगिरे तस्माज्जाता अजावय तं जज्ञं वारिषि पृच्छन् पुरुषं जातमग्रत तेन देवायजन्त साध्या अरुषयश्च यत्पुरुषं व्यदधुं कचिदाव्यकल्पय मुखं किमस्य किं बाहु किमूरपाद उच्यते ब्रह्मणोऽस्य मुखमासीद बाहुराजन्यकृता उरुतयश्च जलवैश्यपदभ्यं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षं शिष्णुद्युः समवर्तत पदभ्यं भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासि राज्यं ग्रीष्म इद्मं शरद्भिः सप्तस्यासना परिधय त्रिसप्तसमिध कृत देवा जज्ञतन्मना अवध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्ता देवतानि धर्माणि प्रथमान्याशं ते अनाकं महिमन सचन्त यत्र पूर्वे सद्यः सन्तिर्देवाः अदभ्यसम्भृता पृथिव्योरसाश्च विश्वकर्मणाः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेते तन्मर्त्यस्य देवत्वमायानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णम् तमसः परस्तमेव विद्वित्वाप्ति मृतुमेति नान्यः पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तु भुवनानि विश्व यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नाम रोचाय ब्रह्म रुचं ब्रह्मं जनयन्तो देवा अग्र तदा ब्रुवन् यस्त्वेवं ब्रह्मणो विद्या तस्य देवा असन्वसे
श्रीश्च अर्ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातम् ईशानीशानामुम ईशान सर्वलोकं महीशान श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातम् ईशानीशानामुम ईशान सर्वलोकं महीशान ॐ श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन् व्यातम् ईशानीशानामुम ईशान सर्वलोकमहीशानम् ॐ नमो नारायण नमस्ते गरुडारूढे पोळा सर्व